स्वधायि स्तोत्रम्। ब्रह्मोवाच। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धसतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद्गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धसतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरा से त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद्गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये दुजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये दुजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्डेन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद्गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन साध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्डेन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्डेन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्डेन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन साध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्डेन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्डेन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां ग्रहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरा से त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापाद्गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसे सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समुद्भूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्चापाद्गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्या स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य युयुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीब्रह्मवैवर्ते महापुराणे नारद नारायण संवादे स्वधा स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।